परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। भक्तियोगः। अर्जुनं वाच एवं सततयुक्ता ये भक्तस्त्वं पर्युपासते ये चाप्याक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्यायुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ता तमा मताः। ये त्वाक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्राग्रमचिन्त्यं च कूटस्थामचलं ध्रुवम् सन्नियम्येनेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूताहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहावर्तिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युं संसारसागरात् भवामि न चिरत्पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अतः ऊर्ध्वं न संशयाः। अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मां चाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रिताः सर्वकर्मफलत्यागं कुरु यदात्मवान्। श्रेयो हि ज्ञानमभ्यसात् ज्ञानो ध्यानो विशिष्यते ध्यानात् कर्मफलत्यागश्चागच्छान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुणा एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सतता योगी यतात्मा दृढनिश्चयः। मय्यार्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षमर्षभयोद्वेगमुक्तो यः स च मे प्रियः। अनादेक्षः शुचिर्दक्षः उदासीनो गताव्यताः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। येन हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् मे प्रियो नरः।